दैनिक पंचांगम। हरे कृष्णा। जय नरसिंहदेवा। सुप्रभातं। नमांसि। स्वस्ति सर्वेभ्यः। षड्विंशत्युत्तर-द्विसहस्रतमे अब्दे मे मासस्य 17 कलियुगाब्दः अष्टाविंशत्युत्तर-एकशताधिक-5सहस्रं श्रीपराभवनामसंवत्सरः चत्वारिंशत्युत्तर-5शतं गौराब्दे उत्तरायणः ग्रीष्म ऋतुः अधिक ज्येष्ठमासः पुरुषोत्तममासः गौरपक्ष सौरमानरीत्या वृषभमासस्य तृतीयदिनम् तिथि प्रतिपदा वासरः भानुवासरः नक्षत्रं कृत्तिका योगः शोभनः करणं चित्तगुण कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु। सत्सङ्गप्राप्तिरस्तु। हरे कृष्ण। पुरुषोत्तम मासस्य शुभाशया। अतिमहत्त्वपूर्णे पुरुषोत्तम मासे किं कर्तव्यं किं न कर्तव्यम् इति वयम् अद्य पश्यामः च। इदानीं वयं जानीमः कथम् अधिकमासः जायते, कथं च सौरचन्द्रचक्रयोः भेदः भवति, तथा च किमर्थम् अयं मासः पुरुषोत्तममासः इति कथ्यते इति। पुरुषोत्तममासे ब्रह्ममुहूर्ते स्नानं कर्तव्यं, नामसङ्कीर्तनं जपं हरिनामसङ्कीर्तनं कर्तव्यं। श्रीमद्भगवद्गीता नित्यपारायणं यथा 15 अध्यायः पुरुषोत्तमयोगः नित्यपारायणं कर्तव्यं। दामोदराष्टकं जप, तदनन्तरं चौराग्रण्यष्टकम् अनेक भजन कर्तव्यं, भजनक्रिया आदि कर्तव्यं। दानं तथा गौसेवा आदि कर्तव्यम्। इदानीं किं किम् अकर्तव्यम् इति अपि वयं जानीमः। नवीनवस्तूनां क्रयः यथा भूमि, गृह, नूतनवाहनम् इति क्रयः मा कुरु इति निषेधः, मा कुरु इति अर्हति। माङ्गलिककार्याणि यथा विवाह, गृहप्रवेशः इति अपि वर्जितः। यथा किमर्थं शुभकार्य माङ्गलिककार्यवर्जितः इत्यस्य उत्तरं वयम् एतत् अयं मासः केवलं भक्त्यार्थम्, अयं मासः भक्तेः, दानस्य, जपस्य, भगवत् आराधनस्य च विशेषतः समर्पितः। इदानीं वयं जानीमः कथम् अधिकमासः जायते, कथं च सौरचन्द्रचक्रयोः भेदः भवति, तथा च किमर्थम् अयं मासः अधिकमासः तदनन्तरं पुरुषोत्तममासः इति कथ्यते। यथा सौरगति, सूर्यः प्रतिदिनम् एकम् अंशं 1 डिग्री एकम् अंशं गच्छति। एकं राशिचक्रं 30 अंशः, प्रायः सूर्यः 30 दिनानि चतुर्-अधिकं 30 days and 0.4 30 दिनानि चतुरधिकं च भागैः सः पूर्णः भवति। एतत् सम्पूर्णं यदि वयं 360 डिग्री 60+300 इति पठामः, तत् 30 अंशः 30 डिग्री एकः राशि जोडियक् राशिः अस्ति। मेष, वृषभ, मिथुन, कर्काटक, सिंह, कन्या, तुला, वृश्चिक, धनुर्, मकर, कुंभ, मीन 12 राशयः सम्पूर्ण ब्रह्माण्डे 30 अंशः प्रत्येकम् एतत् विभाजनम् अस्ति। ततः सौरगति कथं भवति? सूर्य प्रतिदिनं
एकम् अंशं प्रतिदिनम् एकम् अंशम्, अतः 30 दिनानि 30 दिनानि 30 अंशः 30 दिनानि 30 अंशः पूर्णं करोति, पूर्णं भवति। तदनन्तरं चन्द्रः अत्यधिक तीव्रगत्येन पूर्णं चक्रं समाप्यते। पूर्णं चक्रम् इत्यर्थे किं? चन्द्रमासः अमावास्यातः अमावास्यपर्यन्तं प्रायः 29.53 अधिकदिने पूर्णः भवति। एषः चन्द्रचक्रः सूर्यचन्द्रयोः सापेक्षगत्या आधारेण जायते। चन्द्रः एकमासे सम्पूर्णचक्रं पूर्णं करोति, सूर्यः एकमासे 30 अंशः 30 डिग्री पूर्णं करोति। अतः भेदः किं? चन्द्रमासः सौरमासात् शीघ्रं समाप्तः भवति, अतः कालचक्रेण उभयोः मध्ये सूक्ष्मम् असन्तुलनं सञ्चितं भवति। यथा एकचन्द्रमासः पूर्णः भवति, किन्तु सूर्यः एकचन्द्रमासः पूर्णं भवति 29 दिनानि 29.53 29.53 days the moon complete one chakra, किन्तु सूर्यः 30 point something 30 दिनानि, अतः एक दिवस प्रत्येक मासे एकम् अंशं 1 डिग्री और 1 दिवस एक दिवस भेदः अस्ति। अतः 33 मासे 33 month in 33 month 33 degree difference 33 अंशः भेदः अस्ति इति न 33 not 31 31 almost 31 दिनं भेदः अस्ति इति 31 दिनः एकं मासम् अधिकमासम् इत्यर्थम् इति कथ्यते। अधिकमासः कथं भवति? यदा एक चन्द्रमासः पश्यतु, यथा एक चन्द्रमासः पूर्णं भवति किन्तु सूर्य नूतनराशिं न प्रविशति। The lunar phase ended without sun transition. संक्रांति न भवति। अधिकमासः मध्ये सूर्यः कोऽपि राशिनां संक्रांति न करोति। संक्रांति means transit, doesn't go from any of the zodiac. So when the lunar phase starts, before that only sun enters in one rashi, and at the end of lunar phase, after that it enters the other rashi. In between the lunar phase it doesn't enter, then that lunar phase is called adhika masa. That particular lunar phase is called adhika masa or पुरुषोत्तम मास। सारः चन्द्रसौरः चक्रयोः भेदात् कालान्तरात् यः मासः उत्पद्यते, कालान्तरात् difference of the time, by that सः यः मासः उत्पद्यते सः एव अधिकमासः उच्यते, यत्र सूर्यस्य संक्रांति न भवति। So चन्द्रमासस्य शीघ्रसमाप्तिः तथा सौरराशि चक्रस्य दीर्घगतिः इति उभयोः भेदात् कालान्तरेण सञ्चितः असन्तुलनः यदा एकं चन्द्रमासपरिमाणं प्राप्नोति, एकचन्द्रमासं यदा 1 lunar month तत् परिमाणं प्राप्नोति, तदा यः मासः भवति अधिकमासः, सः एव पुरुषोत्तममासः इति अपि उच्यते। एकः कथा अस्ति,
वयं पश्यामः। अ, पौराणिक एका कथा अस्ति, किन्तु तत्पूर्वं मलमासस्य शब्दस्य प्रयोगः किमर्थं? यः मासः सामान्यमासानां मध्ये न गण्यते, यत्र सङ्क्रान्तिः न भवति, सः मासः मलमासः इति केषुचित् स्मृतिषु उच्यते। तदनन्तरं पुरुषोत्तममासः, अयमेव मलमासः भगवता श्रीहरिणा स्वीकृतः, तस्मात् सः मासः पुरुषोत्तममासः इति प्रसिद्धः अभवत्। यथा पौराणिककथा अस्ति, अस्मिन् मासे अन्येषां मासानां मध्ये स्थानं न लब्धं, तथा च सः मासः भगवतः समीपं गत्वा शरणं गृहीतवान्। यथा अस्य मासस्य कोऽपि अधिष्ठातृदेवतं, प्रत्येकमासस्य कश्चन अधिष्ठातृदेवतम् अस्ति, अधिष्ठातृदेवतं, किन्तु अस्य मासस्य कोऽपि अधिष्ठातृदेवतं न। सर्वे अधिष्ठातृदेवैः सर्वैः अयं मासस्य परित्यागं कृतवान्। न कश्चिदपि देवः अस्य मासस्य भारं स्वीकृतवान्। तदनन्तरं तदा सः मासः भगवतः समीपं गत्वा शरणं गृहीतवान्। भगवान् कृष्णस्य समीपं गत्वा शरणं गृहीतवान्। भगवान् च तं स्वकीयम् अङ्गीकृतवान्। अतः इति मासस्य अधिष्ठातृदेवता स्वयं भगवान् अस्ति। स्वयं भगवान् पुरुषोत्तम अधिष्ठातृदेवता यस्य, सः अयं मासः पुरुषोत्तममासः